Gurubhyo Namaha. We'll recite the Panchamadhyaya first once from the Dhyanam, and then little, don't let us not do 120 this thing, 1 person, not like that. Little, we will do that. Okay. Dhyanam Om Ghantashulhalani Shankamusale Chakram Dhanusayakam Hastabjair Datatin Gananta Vilasa Chetam Shutulya Prabham Gauri Deha Samudbhavam Trijagadam Adara Bhutam Mahapurvamatra Saraswati Manubhaje Shumbadi Daidyartini Om Klim Rushiruvacha Pura Shumbani Shumbhabhyam Asurabhyam Sachipate Trailokyam Yanyabhagascha Krita Madabalashrayat Taveva Suryatam Tatvadadikaram Tathaindavam Kaubhera Matayamyam Cha Chakrate Varunasya Cha Taveva Pavanardhim Cha Chakratur Vahnigarma Cha Tato Deva Vinirdhuta Brashtarajya Parajitaha Hridadikara Stridashastabhyam Sarve Nirakritaha Mahasurabhyam Tam Devim Samsmarantya Parajitam Tayasmagam Varo Dhatto Yada Vatsu Smrta Kilaha Bhavatam Nashayishyami Takshanat Paramat Padaha Idi Krutva Matim Deva Himavantam Nageshwaram Jagmustatra Thato Devim Vishnu Mayam Pratushtuhu Deva Ujuhu Namo Devyai Mahadevyai Shivayai Satatam Namaha Namah Prakrutyai Bhadrayai Niyatah Pranatasmatam Raudrayai Namo Nityayai Gauryai Datrei Namo Namaha Jyotsnayai Chendurupinyai Sukhayai Satatam Namaha Kalyanyai Pranatam Vrudyai Siddhyai Kurmo Namo Namaha Nairudhyai Bhubhrutam Lakshmai Sarvanyai Te Namo Namaha Durgayai Durgaparayai Sarayai Sarvakarinyai Kyatyai Tataiva Krishnayai Dhumrayai Satatam Namaha Ati Saumyati Raudrayai Natastasyai Namo Namaha Namo Jagat Pratishthayai Devyai Krutyai Namo Namaha Ya Devi Sarva Bhuteshu Vishnu Mayeti Shabdhita Namastasyai Namo Namaha Ya Devi Sarva Bhuteshu Chetanepyabhidhiyate Namastasyai Namo Namaha Ya Devi Sarva Bhuteshu Buddhirupena Samstita Namastasyai Namo Namaha Ya Devi Sarva Bhuteshu Nidrarupena Samstita Namastasyai Namo Namaha Ya Devi Sarva Bhuteshu Kshuddharupena Samstita Namastasyai Namo Namaha Ya Devi Sarva Bhuteshu Chaya Rupena Samstita
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैर्पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा न सुभगे दुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोत्तदैत्यदापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमप्याययौ तो ये जाह्नव्या नृपनन्दन। सा ब्रवीत्तान् सुरान् शुभ्रोर्भवद्भिः स्तूयतेऽत्र का शरीरकोशतश्चास्या समुद्भूता ब्रवीचिव। स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः।
शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु तथो लोकेषु गीयते तस्यां विनिर्गदायां तु कृष्णा भूत्सापि पार्वती कालिकेति समज्ञाता हिमाचलहृताश्रया तथोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरम् ददर्श चण्डमुण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भायश्चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ती हिमाचलम् नैव तादृक्क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमतिचार्वङ्गी द्योतयन्ती दिशस्द्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं बान्धिते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तदैवोच्चैश्रवाहयः विमानं हंससंयुक्तं मेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेदसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लानपङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरेषा त्वया कृता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भभ्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरभिदधौ तुभ्यम् अग्निशौचे च वाचसि एवं दैत्येन्द्ररत्नानि समस्तान्याकृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येदि वचः शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाप्येदि सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलो देशे दिशोभने सा देवी तां ततः प्राह श्लक्ष्णं मधुरया गिरा दूतोवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन तत्सकाशमिहागतः अव्याहतान्यः सर्वासु यः सदा देवयोनिषु निर्जिता किल दैत्यारिः सहृदाः शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैवं गजरत्नं च हृत्वा देवेन्द्रवाहनं क्षीरोदमदनोद्बोधम् अश्वरत्नं ममामरैः उच्चैश्रवस सम्यक् प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च
रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम् स्वात्वमस्मानुभागच्च यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरुविक्रमम् भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यदः परमैश्वर्यमतुलं प्राप्स्यते मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तथा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा ययेतं दार्यचे जगद् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदिदम् त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिफलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूतोवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाग्रतः त्रैलोक्यकः पुमांस्तिष्ठदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवी किं पुनस्त्री त्वमेकिका इन्द्राद्या सकला देवास्तस्तुरेषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्यसि सम्मुखम् सात्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सात्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु ओम इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये देव्या धूत संवादो नाम पंचमोऽध्यायः।